नमो नमः मित्राणि। अद्य अहं गोभ्राटेश्वर महादेव परिसरे अस्मि। भवन्तः द्रष्टुं शक्नुवन्ति एतत् मन्दिरं लुभुस्थित प्रसिद्ध गोभ्राटेश्वर मन्दिरं वर्तते। अस्य परिसरम् अपि सुन्दरं वर्तते। अत्र अनेकाः देवालयाः सन्ति, मूर्तिनश्च सन्ति। भवन्तः पश्यन्तु, एतत् भगवतः विष्णुस्य प्रतिमां वर्तते। अन्यत् अपि अस्ति। अत्र अमरेश्वरमहादेवस्य तत्र मन्दिरं वर्तते। तत्रापि किञ्चित् किं वर्तते अहं न जानामि। तत्र आकाशभैरव वर्तते। एतत् सुन्दरं मन्दिरं द्रष्टुं भवन्तः अत्र लुभुस्थित गोभ्राटेश्वर महादेवस्य मन्दिरे आगच्छन्तु। इदं लुभु स्थित इयं मन्दिरम् अतीव प्राचीन च वर्तते, अतीव प्रसिद्धा प्राचीना च वर्तते। भवन्तः द्रष्टुं शक्नुवन्ति।